पुराणपर्जन्यदेको भुवनस्य गोप्ता विश्वे निमग्नः पदवीकवीनां त्वञ्जातवेदा भुवनस्य नादः अजस्त्वमग्रे सहिरण्यरेतायज्ञस्तमेकविभुः पुराणः प्राणप्रसूतिर्भुवनस्य यो निर्व्याप्तं तया एकपदेन विश्वम् त्वं विश्वभूर्यो निरपावं सुगर्भः कुमारजेको विशिखः सुधन्वा विदत्यबाणं तरुणार्कवर्णं व्योमान्तरे भासि हिरण्यगर्भः वासात्वया व्योम्निकृतं विमानं दार्क्ष्यः कुमारत्वमरिष्ठनेमिः त्वं वज्रबुद्भूतपतिस्त्वमेव कामप्रजानां निहितासि सोमे स्वाहा स्वधादित्य वशत्करोति रुद्रः पशूनां गुहया निमग्नः धाता विधाता पवनः सुपर्णो विष्णुर्वराहो रजनीरहश्च